अभिवादये, अहमस्मि गवीशः द्विवेदी। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। ऑपरेशन सिन्दूर इत्येतस्य विशेषाभियानसञ्चालनस्य अनन्तरं पाकिस्तान प्रायोजितातङ्कवादं विरुध्य भारतस्य कठोरदृष्टिं जगत्समक्षं समुपस्थापयितुं प्रेषितैः सर्वदलीयप्रतिनिधिमण्डलैः समं प्रधानमन्त्री नरेन्द्रमोदी मिलितवान्। मेलनक्रमे प्रतिनिधिमण्डलैः प्रधानमन्त्रिणः समक्षं स्वीयानुभवाः विज्ञापिताः। ध्येयं यत् 33 देशेषु अथ यूरोपीयसङ्घं प्रेषितेषु 7 सर्वदलीयप्रतिनिधिमण्डलेषु भूयोऽपि 50 सदस्याः वर्तमानसमये सांसदाः सन्ति इति। तावत् प्रधानमन्त्री नरेन्द्रमोदी सामाजिके सञ्जालपटले एक्स इत्यत्र लिखितवान् यत् विभिन्नेषु देशेषु भारतस्य प्रतिनिधित्वं कुर्वतां विभिन्नानां प्रतिनिधिमण्डलानां सदस्यैः समं मिलितवान्। अत्रान्तरे शान्तिं प्रति भारतस्य प्रतिबद्धता विषये आतङ्कवादोन्मूलनस्य आवश्यकतायां च विस्तृतचर्चां कृतवान्। वयं गर्वम् अनुभवामः यत् प्रतिनिधिमण्डलेन प्रभावशालीरीत्या भारतीया दृष्टिः अन्ताराष्ट्रियमञ्चेषु उपस्थापिता इति। विदेशमन्त्री डॉक्टर एस जयशंकरः बेल्जियम देशे यूरोपीय संघस्य विदेशप्रकरणानां सुरक्षानीतेः च उच्चप्रतिनिधिना काजा कालास इत्येतेन समं संयुक्तं वार्ताहरसम्मेलनं सम्बोधितवान्। विदेशमन्त्री उक्तवान् यत् आतङ्कवादस्य विषये शून्यसहिष्णुता नीतिः आश्रयणीया। एतस्मिन् विषये विदेशमन्त्री सुदृढान्ताराष्ट्रियसहयोगस्य आवश्यकताम् अपि सविशेषं कथितवान्। We strongly believe that there must be zero tolerance for terrorism in all its forms and manifestations. In that context, it is also essential that we never yield to nuclear blackmail. This is a shared and interconnected challenge for the global community, and it is imperative that there is strong international cooperation and understanding on the matter. विदेशमन्त्री डॉक्टर एस जयशंकरः 7 दिवसीयायां विदेशयात्रायाम् अस्ति। स्वयात्राक्रमे डॉक्टर एस जयशंकरः बेल्जियम लग्जमबर्ग देशयोः प्रवासी भारतीयैः सह संवादं कृतवान्। भारत बेल्जियम सम्बन्धेषु सततं प्रगतेः विकासस्य च दिशि भारतस्य सक्रियां भूमिकां तत्र असौ प्रकाशितवान्। सहैव वैश्विकस्तरे आतङ्कवादं विरुध्य कठोरतया समुत्तरितुं सविशेषम् असौ ख्यापितवान्। नरेन्द्रमोदिनः नेतृत्वे केन्द्रप्रशासनस्य 11 वर्षाणि पूर्णानि जातानि। 11 वर्षाणाम् एषा यात्रा सेवा सुशासन निर्धनकल्याणेभ्यः समर्पिता आसीत्। एषु वर्षेषु भारतेन आर्थिकसामाजिकपरेषु वैश्विकमञ्चेषु उल्लेखनीया प्रगतिः कृता अस्ति। एतस्मिन् विषये एव ख्यापयन्तः राष्ट्रियजनतान्त्रिकसंयुतिप्रशासनस्य केन्द्रीयमन्त्रिणः राज्यानां मुख्यमन्त्रिणः च पत्रकारवार्ताः आयोजयन्तः सन्ति। एतस्मिन्नेव क्रमे केन्द्रीयमन्त्री जी किशन रेड्डी उक्तवान् यत् प्रधानमन्त्रिणा मोदिना पूर्णसमर्पणभावेन देशस्य सेवा कृता अथ अन्यान् अपि असौ स्वीयकार्ये नियोजयति। तत्रैव केन्द्रीयमन्त्री किरेन रिजिजुः निर्धनकल्याणान्न योजनाम् उल्लिखितवान्। असौ उक्तवान् एतस्याः योजनायाः लाभं प्रतिग्रामम् आप्नोति इति। मोदी जी विश्वास दिया है, जो मेहनत किया है अभी तक उससे ज्यादा और मेहनत आने वाले इस 4 साल में काम करके जो देश के सेवा में और डेडिकेशंस का काम करने के लिए पूरे एडमिनिस्ट्रेशन को और मिनिस्टर्स को साथ लेकर आगे बढ़ने के लिए निर्णय किया है। आने वाले दिन में उसका रिजल्ट और पूरा देश के सामने दिखेगा। प्रधानमंत्री गरीब कल्याण अन्न योजना ये शुरुआत किया था कोविड के समय में। जब कैबिनेट में ये बात आया, पहली बार 2 लाख करोड़ जाएगा। अगर इतना 80 करोड़ लोगों को खाना फ्री में पहुंचाना है तो मोदी जी ने मेहनत करके एग्रीकल्चर प्रोडक्शन अच्छा था, खाना तो हमारा यहाँ सफिशिएंट हो गया, चावल धान। तो ये कैबिनेट में जब चर्चा हुआ, लेकिन प्राइम मिनिस्टर ने बोला कुछ भी करना है मगर हिंदुस्तान का कोई भी गरीब खाली पेट नहीं सोना चाहिए, हम ये स्कीम लागू करेगा। और कैबिनेट में आया और हम लोगों ने इसको पारित किया और आज गांव तक पहुंच रहा है।
केन्द्रीय मंत्री सर्बानंद सोनोवालः मोदी प्रशासनस्य 11 वर्षपूर्त्यवसरे उक्तवान् यत् वयं भाग्यशालिनः स्मः यतः हि प्रधानमन्त्रीरूपेण नरेन्द्रमोदिनं वयं प्राप्तवन्तः। एषः तावत् प्रधानमन्त्रिणः मोदिनः सत्यनिष्ठायाः समर्पितप्रयासानां च परिणामः अस्ति यत् पूर्वोत्तरक्षेत्रम् अधुना तीव्रगत्या विकासपथे अग्रेसरम् अस्ति इति। To make Northeast one of the leading important kind of zone for the entire country, and ultimately Honorable Prime Minister has given very clear direction that in the near future Northeast must be the important hub of the entire Southeast Asia. So this is the vision of Honorable Prime Minister Narendra Modi. This is the support, and ultimately every Council of Ministers visited this region more than 800 times, and Honorable Prime Minister himself visited more than 70 times. So this reflects his earnest effort and also his honest effort for the growth of Northeast. तत्रैव तावत् प्रशासनस्य 11 वर्षपूर्तिप्रसंगे केन्द्रीय मंत्री प्रह्लाद जोशी उक्तवान् 11 वर्षेषु स्थिरप्रशासनस्य कारणेन देशे प्रत्येकस्मिन् क्षेत्रे विकासः अभवत्। असौ उक्तवान् यत् प्रधानमन्त्रिणः मोदिनः नेतृत्वे देशे विगतेषु 11 वर्षेषु अभूतपूर्वं कार्यं सञ्जातम् इति। I can say this is the युग प्रवर्तक 11 साल है, जहाँ तक stable government, able leadership, because of the stability and ability, इससे आधार पर ग्रोथ अच्छा हुआ है, जीडीपी वगैरह। जीडीपी अच्छा है इसलिए डेवलपमेंट अच्छा हुआ है, डेवलपमेंट अच्छा है इसलिए प्रॉस्पेरिटी हुआ है, प्रॉस्पेरिटी हुआ है इसलिए वेल्थ इंप्रूवमेंट हुआ है, और पॉलिसी पैरालिसिस एक कॉमन चीज बन गया था देश में। अंडर द लीडरशिप ऑफ प्राइम मिनिस्टर श्री मोदी ये पॉलिसी पैरालिसिस हमने पूरा खत्म कर दिया। भारतस्य क्षेत्रीयम् इतिहासं स्रष्टुं सर्वथा सिद्धः अस्ति कैप्टन शुभांशु शुक्लः। वर्षदशकचतुष्टये अन्ताराष्ट्रियान्तरिक्षस्थानके यात्राकर्ता असौ प्रथमः भारतीयनागरिकः भवेत्। इदमैतिहासिकम् अभियानम् एक्सियोम् 4 इत्येतस्य अन्तर्गतं क्रियमाणमस्ति, यस्य नाम आकाशगंगा इति अस्ति। शुभांशु शुक्लः अद्य प्रक्षेप्यमाणस्य एक्सियोम् 4 इत्याख्यस्य अभियानस्य मिशन पायलट इति अभियानसंवाहकत्वेन भारतस्य प्रतिनिधित्वं कुर्यात्। अन्तरिक्षगतम् एतत् अभियानं नासा इत्यस्य कैनेडा स्पेस सेंटर इत्येतस्मात् केन्द्रात् स्पेसएक्स इत्याख्यस्य क्रू ड्रैगन C213 प्रक्षेपकेण प्रस्थितं भवेत्। भारतीय समयानुसारम् एतत् प्रक्षेपणं तावत् अद्य सायं 5:30 वादने भवेत्। केन्द्रीय वित्त मंत्रिपदासीना निर्मला सीतारामन वर्या मुंबई महानगरे आयोजितस्य वित्तीय स्थिरता विकास परिषदः च 29तमस्य उपवेशनस्य अध्यक्षतां कृतवती। अत्र उपवेशने केन्द्रीय वित्त राज्य मंत्री पंकज चौधरी इत्येषः, भारतीय रिजर्व बैंकस्य अध्यक्षः, वित्त सचिवः, आर्थिक प्रकरणानां विभागस्य सचिवः अथ अन्य संस्थानानां अधिकारिणः अपि सम्मिलिताः अभवन्। केन्द्रीय मंत्री जितेन्द्र सिंहः संयुक्त राष्ट्र महासागर सम्मेलने सहभागितां कर्तुं फ्रांस देशस्य नीस स्थलं गतः अस्ति। तत्र असौ उक्तवान् यत् प्रधानमन्त्रिणा मोदिनः नेतृत्वे भारतेन सतत विकासलक्ष्यम् अवाप्तम्। अथ द्वितीय संयुक्त राष्ट्र सम्मेलनस्य अनन्तरं भारतेन महत्वपूर्णा प्रगतिः कृता अस्ति। ध्येयं यत् ऐषमः सम्मेलनस्य विषयः अस्ति समुद्र संरक्षणार्थं स्थायित्वेन उपयोगार्थं च कार्येषु तीव्रतानयनम् अथ सर्वेषु कलाकारेषु ऐक्यस्थापनम् इति। Under the leadership of Prime Minister Narendra Modi, I am pleased to reaffirm India's unwavering commitment to the Sustainable Development Goal SDG 14. Since the second United Nations Ocean Conference, India has made significant progress, which is also relevant to the theme of this year's conference, that is
accelerating action and mobilizing all actors to conserve and sustainably use the ocean. संयुक्त राज्य अमेरिका देशस्य कैलिफोर्निया राज्यस्य लॉस एंजेलिस नगरे गतेभ्यः अनेकदिवसेभ्यः हिंसा प्रवर्तमाना अस्ति। अवैध प्रवासिनः ततः बहिः कर्तुं नियमनीतिविरोधे समाचर्यमाणे प्रदर्शनावधौ हिंसाचारः जायमानः अस्ति। अत्रान्तरे आरक्षिणां प्रदर्शनकारिणां च मध्ये संघर्षः अपि आचरितं गतः इति ध्यात्वा प्रशासनेन 2000 नेशनल गार्ड इत्याख्यम् अतिरिक्तं सुरक्षाबलं तत्र नियोजितमस्ति। एतस्मिन् प्रकरणे डोनाल्ड ट्रम्प इति प्रशासनं प्रदर्शनकारिणः विरुद्ध्य कठोरदृष्टिं सन्धारयति। तावत् ट्रम्प इत्येषः प्रदर्शनकारिणः विदेशीशत्रुत्वेन कथितवान्। दिल्लीं समेत्य सम्पूर्णे अपि उत्तरभारते उष्णप्रकोपः प्रवर्धते। एतद्ध्यात्वा ऋतुविज्ञानविभागेन अनेकेषु राज्येषु रक्तवर्णीया सञ्चेतना अथ अनेकेषु भागेषु पीतवर्णपरा नारङ्गवर्णीया च सञ्चेतना प्रकाशिता अस्ति। उष्णप्रकोपकारणेन सामान्यं जनजीवनं दुष्प्रभावितं दृश्यते। तत्रैव ऋतुविज्ञानविभागेन बिहारराज्ये ऋतौ परिवर्तनस्य अर्थात् प्रावृषः आगमनकालः अपि संसूचितः अस्ति। एतदतिरिच्य ऋतुविभागेन मराठवाड़ा, मध्यमहाराष्ट्र, कर्णाटक, तेलंगाना, तमिलनाडु राज्यैः सममेव उत्तरपूर्ववर्ति भागे अतिवृष्टेः अपि संभावना प्रकटिता अस्ति इति। संस्कृत क्षेत्रीयस्य वैश्विक संघटनस्य संस्कृत भारत्याः उत्तरक्षेत्रद्वारा जून मासस्य 7 दिनाङ्कतः 18 दिनाङ्कपर्यन्तं 12 दिवसीयस्य क्षेत्रीय शिक्षक प्रशिक्षणवर्गस्य आयोजनं दिल्ल्याः प्रतिष्ठिते मयूरविहारस्थिते ANS वरिष्ठ माध्यमिक विद्यालये समायोज्यमानमस्ति। ध्यातव्यमस्ति यत् संघटनस्य क्षेत्ररचनायाः अनुसारम् उत्तरक्षेत्रे जम्मू कश्मीर, पंजाब, हिमाचल प्रदेश, हरियाणा, दिल्ली इत्येतेषां 5 प्रान्तानां गणना भवति। उत्तरक्षेत्रस्य अस्य वर्गस्य उद्घाटनकार्यक्रमः तावत् गतशनिवासरे सम्पन्नः। उद्घाटनसत्रे संघटनपक्षतः मुख्यवक्तृत्वेन संस्कृतभारत्याः उत्तरक्षेत्रस्य मन्त्री कौशलकिशोरः समुपस्थितः। तत्रैव प्रसिद्धः समाजसेवी श्री खाटूश्याम दिल्ली धाम्नः संस्थापकः अथ अन्येषां च प्रमुखजनानां तत्र गरिममयी उपस्थितिः आसीत्। कार्यक्रमे तस्मिन् मुख्यवक्ता स्वीये वक्तव्ये प्रोक्तवान् यत् संस्कृतभाषायाः माध्यमेन समाजस्य जागरणं भवति, अपि च संस्कृतद्वारा भारतं विश्वगुरुपदे आसीनं भविष्यति। भारतं विश्वगुरुः आसीत्, अस्य च मूलेऽपि संस्कृतमेव कारणमस्ति। अत एव 10 दिवसीय सम्भाषणशिबिरस्य माध्यमेन पुनरेकदा भारतं विश्वगुरुपदे आरूढं कर्तुं वयं प्रयत्नरताः भवेम। अन्ते तावत् प्रमुखाः वार्ताः। भारतीयान्तरिक्षयात्री शुभांशु शुक्लः अद्य संयुक्तराज्य अमेरिकादेशस्य फ्लोरिडा इत्यतः एक्सियोम 4 इत्यभियानस्य अन्तर्गतम् अन्ताराष्ट्रियान्तरिक्षकेन्द्रस्य प्रथमयात्रां कर्तुं भवेत् प्रस्थितः। विदेशमन्त्री डॉक्टर एस जयशंकरः यूरोपीय संसद सदस्यान् अमिलत्। द्विपक्षीयसम्बन्धेषु वैश्विकप्रकरणेषु च अभवत् चर्चा। उत्तरभारते उष्णतापेन जनजीवनं दुष्प्रभावितं। राजस्थानस्य कृते रक्तवर्णीया सञ्चेतना अस्ति प्रकाशिता। तत्रैव दिल्ल्याम् आगामिषु कतिपयदिनेषु प्रवर्तिता भवेत् नारङ्गवर्णीया सञ्चेतना। लॉस एंजेलिस इत्यत्र विरोधप्रदर्शनं प्रवर्तमानं। ट्रम्प इत्यसौ प्रदर्शनकारिणः वैदेशिकशत्रुत्वेन ख्यापितवान्। सैन्यबलप्रेषणपरस्य निर्णयस्य कृतं रक्षणम्। दक्षिणाफ्रीका अथ ऑस्ट्रेलिया इत्येतयोः दलयोः लण्डनस्थिते लॉर्ड्स क्रीडाङ्गणे विश्वनिकषप्रतियोगितायां भवेत् साम्मुख्यम्। एतत् हि वार्तासंस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन्मङ्गलं भूयात्।